अतः परं प्रवक्ष्यामि आचार्यस्य महात्मनः वैखानसस्य देवस्य स्तोत्रपाठमितं परम्। यः पठे शृणुयान् नित्यं वैखानसकुलोद्भवः इह लोके सुखं भुङ्क्त्वा स याति परमां गतिम्। ॐ देवराजदयापात्रं दीभक्त्यादिगुणार्णवं दृक्वादिमुनिभिर्मान्यं वन्दे विघ्नो मुनिं श्रीलक्ष्मीवल्लभारम्भां विघ्नो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। वन्दे विघ्नसं साक्षात् यादुमूर्तिं ऋषिं परम् ऋग्वादिमुनिशिष्टारं सूत्रनत्नपवर्तकम्। नारायण पिता यस्य माता चापि हरिप्रिया। ऋग्वादिमुनेः पुत्रा तस्मै श्रीविघ्नसे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सौरस्मार्तादिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विघ्नसे नमः। श्रुतिस्मृतिनदीपूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुपत्युदकं सुप्तं तस्मै वन्दे श्रीविष्णुर्नमः। नारायणस्य यस्यात्मा विघ्ना इति वर्तते। वेद वेदाङ्गतत्त्वज्ञं तं वन्दे विघ्नो मुनिम्। श्रावणे मासि सम्भूतं श्रावणे शुक्लवक्षके पद्मनाभवनो जातं विष्णुपूजा विशारदम्। उषासने समासीनं ऊर्ध्वपुण्ड्रपवित्रकं किरीटहाराभरण कुण्डलाङ्गदभूषितं शिखायज्ञोपवीताभ्यां दण्डेन विराजितं वरदाभय हस्तं च शङ्खचक्रधरं प्रभुम्। पद्मञ्चदक्षिणे हस्ते दारिणं पीतवाससं कमण्डलु कटाभ्यां वै ब्रह्मशिखनगणसेवितं तुलसी पद्ममालाभिस्तव शाससुशोभितं पारमार्थिकमन्त्रज्ञं विघ्नो मुनिमाश्रये। शङ्कारिं वरदावयोधृतचतुर्बाहुं रवानन्दनम् अस्ताब्जं हरिमानसोद्भवमहं पद्मोद्भवस्याग्रजम् उद्यद्दण्डकमण्डलादिपलितं गर्भस्थचक्राङ्गणम् वन्दे शङ्करिनाजिनं विघ्नसं योगप्रभावल्लभम्। हेमाचारं स्फटिकसदृशं विद्युदुत्पन्नभासं विद्यानादं कुशपरिलसत्केसनं दण्डपाणिम्। वेदारावं मृडुमय महावाहनं तोच्चतुष्कं बिम्बीजन्तं विघ्नसमहं प्राप्तवन्दं भजामि। वेदान्तवेद्य निखिलार्थविदां वदिष्टं चक्राभयाब्ज वरदोदित हस्तशङ्खं केयूरहारमणिर्वीरै विभूषं शान्तं सदा विनसं मुनिमाश्रयामि। कण्ठावलक्ष्ण तुलसी ललिनाक्षमाला कान्त्यावलिप्तविर्वीणभुजान्तरालं स्वर्णाम्बुजातवदलोलसदु दूर्वपुण्ड्रम् शान्तं सदा विघ्नसं मुनिमाश्रयामि। नारायणाङ्घ्रिजलजद्वय सप्तचित्तं राजत्किरीटमणिकुण्डलभूषिताङ्गं वाल्मीकि मुख्यमुनिभिर्वन्दनीयं शान्तं सदा विघ्नसं मुनिमाश्रयामि। श्रीवासुदेव शरणाम्बुजभृङ्गराजं कामादितोषारणं परविष्णुरूपं वैकानसाचितपदं परमं पवित्रं शान्तं सदा विघ्नसं मुनिमाश्रयामि। चन्द्रादित्यसुलोचनं मम गुरुं क्षीराब्धिकन्यासुतं सूत्रानन्दसमन्त्रनन्दविदुषाम् अज्ञानविच्छेदनम् भक्तानन्दगुणप्रदं विघ्नसं नित्यं प्रपद्ये विभुम्। येषामासीदादिवैकानसानां जन्मक्षेत्रं नैमिषारण्यभूमिः देवो येषां देवकी पुण्यराशिः तेषां पाद द्वन्द्ववत्वं प्रपद्ये। भव्याय मौनिवर्याय परिभूताय वाग्मिने योगप्रभासमेताय श्रीमद्विनसे नमः। लक्ष्मीवल्लभसङ्कल्पवल्लभाय महात्मने श्रीमद्विनसे भूयाय नित्यश्री नित्यमङ्गलम्।